Please like and subscribe Tanisha's Classics and press the bell icon. ॐ अथ प्रदोषस्तोत्रं श्रीगणेशाय नमः। जय देव जगन्नाथ जय शंकर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्यनिराधार जय विश्वंभराव्यय जय विश्वैकवन्देश जय नागेन्द्रभूषण जय गौरीपते शंभो जय चंद्रार्धशेखर जय कोट्यर्कसंकाश जयानंतगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्यनिरञ्जन जय नाथ कृपा सिन्धो जय भक्तार्तिभञ्जन जय दुस्तर संसार सागरोत्तारण प्रभो प्रसीद मे महादेव संसारार्तस्य खिद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्कर। दरिद्रः प्रार्थयेद्देवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरं दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात् तव शङ्कर। शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजाः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः दुर्भिक्षमरिसन्तापा शमं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः। एवमाराधयेद्देवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पश्चात् दक्षिणाभिश्च पूजयेत् सर्वपापक्षयकरी सर्वरोगनिवारणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। ॐ अथ प्रदोषस्तोत्रं श्रीगणेशाय नमः। जय देव जगन्नाथ जय शंकर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्यनिराधार जय विश्वंभराव्यय जय विश्वैकवन्देश जय नागेन्द्रभूषण जय गौरीपते शंभो जय चंद्रार्धशेखर जय कोट्यर्कसंकाश जयानंतगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्यनिरञ्जन जय नाथ कृपा सिन्धो जय भक्तार्तिभञ्जन जय दुस्तर संसार सागरोत्तारण प्रभो प्रसीद मे महादेव संसारार्तस्य खिद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्कर। दरिद्रः प्रार्थयेद्देवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरं दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात् तव शङ्कर। शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजाः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः दुर्भिक्षमरिसन्तापा शमं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः। एवमाराधयेद्देवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पश्चात् दक्षिणाभिश्च पूजयेत् सर्वपापक्षयकरी सर्वरोगनिवारणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। ॐ अथ प्रदोषस्तोत्रं श्रीगणेशाय नमः। जय देव जगन्नाथ जय शंकर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्यनिराधार जय विश्वंभराव्यय जय विश्वैकवन्देश जय नागेन्द्रभूषण जय गौरीपते शंभो जय चंद्रार्धशेखर जय कोट्यर्कसंकाश जयानंतगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्यनिरञ्जन जय नाथ कृपा सिन्धो जय भक्तार्तिभञ्जन जय दुस्तर संसार सागरोत्तारण प्रभो प्रसीद मे महादेव संसारार्तस्य खिद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्कर। दरिद्रः प्रार्थयेद्देवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरं। दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात् तव शङ्कर। शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजाः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः। दुर्भिक्षमरिसन्तापाशमं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः। एवमाराधयेद्देवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पश्चात् दक्षिणाभिश्च पूजयेत्। सर्वपापक्षयकरी सर्वरोगनिवारणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। ॐ अथ प्रदोषस्तोत्रं। श्रीगणेशाय नमः। जय देव जगन्नाथ जय शंकर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्यनिराधार जय विश्वंभराव्यय जय विश्वैकवन्देश जय नागेन्द्रभूषण जय गौरीपते शंभो जय चंद्रार्धशेखर जय कोट्यर्कसंकाश जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्यनिरञ्जन जय नाथ कृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तर संसार सागरोत्तारण प्रभो प्रसीद मे महादेव संसारार्तस्य खिद्यतः। सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर। महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्कर। दरिद्रः प्रार्थयेद्देवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरं। दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात् तव शङ्कर। शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजाः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः। दुर्भिक्षमरिसन्तापाशमं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः। एवमाराधयेद्देवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पश्चात् दक्षिणाभिश्च पूजयेत्। सर्वपापक्षयकरी सर्वरोगनिवारणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। ॐ अथ प्रदोषस्तोत्रं। श्रीगणेशाय नमः। जय देव जगन्नाथ जय शंकर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्यनिराधार जय विश्वंभराव्यय जय विश्वैकवन्देश जय नागेन्द्रभूषण जय गौरीपते शंभो जय चंद्रार्धशेखर जय कोट्यर्कसंकाश जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्यनिरञ्जन जय नाथ कृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तर संसार सागरोत्तारण प्रभो प्रसीद मे महादेव संसारार्तस्य खिद्यतः। सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर। महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्कर। दरिद्रः प्रार्थयेद्देवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरं। दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात् तव शङ्कर। शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजाः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः। दुर्भिक्षमरिसन्तापाशमं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः। एवमाराधयेद्देवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पश्चात् दक्षिणाभिश्च पूजयेत्। सर्वपापक्षयकरी सर्वरोगनिवारणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। ॐ अथ प्रदोषस्तोत्रं। श्रीगणेशाय नमः। जय देव जगन्नाथ जय शंकर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्यनिराधार जय विश्वंभराव्यय जय विश्वैकवन्देश जय नागेन्द्रभूषण जय गौरीपते शम्भो जय चन्द्रार्धशेखर। जय कोट्यर्कसङ्काश जयानन्तगुणाश्रय। जय भद्रविरूपाक्ष जयाचिन्त्यनिरञ्जन। जय नाथ कृपासिन्धो जय भक्तार्तिभञ्जन। जय दुस्तर संसार सागरोत्तारण प्रभो। प्रसीद मे महादेव संसारार्तस्य खिद्यतः। सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर। महादारिद्र्यमग्नस्य महापापहतस्य च। महाशोकनिविष्टस्य महारोगातुरस्य च। ऋणभारपरीतस्य दह्यमानस्य कर्मभिः। ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्कर। दरिद्रः प्रार्थयेद्देवं प्रदोषे गिरिजापतिम्। अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरम्। दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः। ममास्तु नित्यमानन्दः प्रसादात् तव शङ्कर। शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजाः। नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः। दुर्भिक्षमरिसन्तापा शमं यान्तु महीतले। सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः। एवमाराधयेद्देवं पूजान्ते गिरिजापतिं। ब्राह्मणान् भोजयेत् पश्चात् दक्षिणाभिश्च पूजयेत्। सर्वपापक्षयकरी सर्वरोगनिवारणी। शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। ॐ अथ प्रदोषस्तोत्रम्। श्रीगणेशाय नमः। जय देव जगन्नाथ जय शङ्कर शाश्वत। जय सर्वसुराध्यक्ष जय सर्वसुरार्चित। जय सर्वगुणातीत जय सर्ववरप्रद। जय नित्यनिराधार जय विश्वम्भराव्यय। जय विश्वैकवन्देश जय नागेन्द्रभूषण। जय गौरीपते शम्भो जय चन्द्रार्धशेखर। जय कोट्यर्कसङ्काश जयानन्तगुणाश्रय। जय भद्रविरूपाक्ष जयाचिन्त्यनिरञ्जन। जय नाथ कृपासिन्धो जय भक्तार्तिभञ्जन। जय दुस्तर संसार सागरोत्तारण प्रभो। प्रसीद मे महादेव संसारार्तस्य खिद्यतः। सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर। महादारिद्र्यमग्नस्य महापापहतस्य च। महाशोकनिविष्टस्य महारोगातुरस्य च। ऋणभारपरीतस्य दह्यमानस्य कर्मभिः। ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्कर। दरिद्रः प्रार्थयेद्देवं प्रदोषे गिरिजापतिम्। अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरम्। दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः। ममास्तु नित्यमानन्दः प्रसादात् तव शङ्कर। शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजाः। नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः। दुर्भिक्षमरिसन्तापा शमं यान्तु महीतले। सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः। एवमाराधयेद्देवं पूजान्ते गिरिजापतिं। ब्राह्मणान् भोजयेत् पश्चात् दक्षिणाभिश्च पूजयेत्। सर्वपापक्षयकरी सर्वरोगनिवारणी। शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। ॐ अथ प्रदोषस्तोत्रम्। श्रीगणेशाय नमः। जय देव जगन्नाथ जय शङ्कर शाश्वत। जय सर्वसुराध्यक्ष जय सर्वसुरार्चित। जय सर्वगुणातीत जय सर्ववरप्रद। जय नित्यनिराधार जय विश्वम्भराव्यय। जय विश्वैकवन्देश जय नागेन्द्रभूषण। जय गौरीपते शम्भो जय चन्द्रार्धशेखर। जय कोट्यर्कसङ्काश जयानन्तगुणाश्रय। जय भद्रविरूपाक्ष जयाचिन्त्यनिरञ्जन। जय नाथ कृपासिन्धो जय भक्तार्तिभञ्जन। जय दुस्तर संसार सागरोत्तारण प्रभो। प्रसीद मे महादेव संसारार्तस्य खिद्यतः। सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर। महादारिद्र्यमग्नस्य महापापहतस्य च। महाशोकनिविष्टस्य महारोगातुरस्य च। ऋणभारपरीतस्य दह्यमानस्य कर्मभिः। ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्कर। दरिद्रः प्रार्थयेद्देवं प्रदोषे गिरिजापतिम्। अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरम्। दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः। ममास्तु नित्यमानन्दः प्रसादात् तव शङ्कर। शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजाः। नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः। दुर्भिक्षमरिसन्तापा शमं यान्तु महीतले। सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः। एवमाराधयेद्देवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पश्चाद्दक्षिणाभिश्च पूजयेत्। सर्वपापक्षयकरी सर्वरोगनिवारणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। ॐ अथ प्रदोषस्तोत्रम्। श्रीगणेशाय नमः। जय देव जगन्नाथ जय शंकर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्यनिराधार जय विश्वंभराव्यय जय विश्वैकवन्देश जय नागेन्द्रभूषण जय गौरीपते शंभो जय चन्द्रार्धशेखर जय कोट्यर्कसङ्काश जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्यनिरञ्जन जय नाथ कृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तर संसार सागरोत्तारण प्रभो प्रसीद मे महादेव संसारार्तस्य खिद्यतः। सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर। महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्कर। दरिद्रः प्रार्थयेद्देवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरम्। दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात् तव शङ्कर। शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजाः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः। दुर्भिक्षमरिसन्तापा शमं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः। एवमाराधयेद्देवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पश्चाद्दक्षिणाभिश्च पूजयेत्। सर्वपापक्षयकरी सर्वरोगनिवारणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। ॐ अथ प्रदोषस्तोत्रम्। श्रीगणेशाय नमः। जय देव जगन्नाथ जय शंकर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्यनिराधार जय विश्वंभराव्यय जय विश्वैकवन्देश जय नागेन्द्रभूषण जय गौरीपते शंभो जय चन्द्रार्धशेखर जय कोट्यर्कसङ्काश जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्यनिरञ्जन जय नाथ कृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तर संसार सागरोत्तारण प्रभो प्रसीद मे महादेव संसारार्तस्य खिद्यतः। सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर। महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्कर। दरिद्रः प्रार्थयेद्देवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरम्। दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात् तव शङ्कर। शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजाः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः। दुर्भिक्षमरिसन्तापा शमं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः। एवमाराधयेद्देवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पश्चाद्दक्षिणाभिश्च पूजयेत्। सर्वपापक्षयकरी सर्वरोगनिवारणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। ॐ अथ प्रदोषस्तोत्रम्। श्रीगणेशाय नमः। जय देव जगन्नाथ जय शंकर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्यनिराधार जय विश्वंभराव्यय जय विश्वैकवन्देश जय नागेन्द्रभूषण जय गौरीपते शंभो जय चन्द्रार्धशेखर जय कोट्यर्कसङ्काश जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्यनिरञ्जन जय नाथ कृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तर संसार सागरोत्तारण प्रभो प्रसीद मे महादेव संसारार्तस्य खिद्यतः। सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर। महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्कर। दरिद्रः प्रार्थयेद्देवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरं। दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात् तव शङ्कर। शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजाः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः। दुर्भिक्षमरिसन्तापाशमं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः। एवमाराधयेद्देवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पश्चाद्दक्षिणाभिश्च पूजयेत्। सर्वपापक्षयकरी सर्वरोगनिवारणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा।